हरि ओम् सर्वेभ्यः भागवतरसरसिकेभ्यः सुप्रभातम्। नमांसि भूयांसि भगवत् तत्त्वस्य यदा अनुभवः भवति अथवा भगवतः श्रीकृष्णस्य परब्रह्मणः वा यदा साक्षात्कारः भवति तदा साक्षात्कारे सति किं भवति इति श्लोके इत्थं व्याख्यातं सूतेन। भिद्यते हृदये ग्रन्थि छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि दृष्ट एवात्मनि स्वरे दृष्ट एवात्मनि स्वरे। सूत उवाच हे शौनकादय हरिषयः एवम् आत्मनीश्वरे आत्मनि ईश्वरे आत्मनीश्वरे दृष्टः अर्थात् यदा आत्मस्वरूपेश्वरः परब्रह्मणः साक्षात्कारः भवति यद्वा दर्शनं भवति तदा तस्य आत्मनि ईश्वरे दृष्टे सति भिद्यते हृदयग्रन्थिः हृदयग्रन्थिः भिद्यते अर्थात् मनसि या कर्मबन्धनरूपा ग्रन्थिः वर्तते श्रीकृष्णस्य दर्शने सति छिन्ना भवति सा ग्रन्थिः त्रुटिता भवति सा ग्रन्थिः नश्यति इत्यर्थः। छिद्यन्ते सर्वसंशयाः सर्वे संशयाः छिद्यन्ते आत्मविषयकाः संशयाः सर्वे नश्यन्ति इति तथा च अस्य शीयन्ते चास्य कर्माणि तथा च अस्य मनसः सर्वाणि कर्माणि सर्वाणि कर्मबन्धनानि क्षीयन्ते क्षीणानि भवन्ति इति अथवा नश्यन्ति इति। कथनस्य भावोऽयं यदा भगवतः श्रीकृष्णस्य चरणयोः प्रेमा भक्तिः भवति तदा सर्वाः कामनाः वासनाः नश्यन्ति मनः निर्मलं प्रफुल्लितं भवति निर्मलं मनः भगवतः विशिष्टं ज्ञानं प्राप्नोति तत् परं तत्त्वम् अनुभवति इति। एवं यदा निर्मलमनसा भगवतः श्रीकृष्णस्य दर्शनं भवति तदा तस्मिन् आत्मनि ईश्वरस्य दर्शने सति हृदयस्थिता ज्ञानरूपा ग्रन्थिः त्रुटिता भवति आत्मनः विषयकाः यावन्तः संशयाः सन्ति ते सर्वे संशयाः नश्यन्ति तथा च सर्वाणि कर्माणि क्षीयन्ते क्षीणानि भवन्ति इत्यर्थः। नमो नमः धन्यवादाः।